अभिवादये अहमस्मि गवीशद्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। म्यांमार देशस्य राष्ट्रपतिः अद्य प्रभृति भारतयात्रायां बोधगयायां महाबोधिमन्दिरे असौ कुर्यात् दर्शनं। सायंकाले दिल्ल्यां विदेशमन्त्रिणा सह भवेत् तदीयं मेलनम्। भारत-पाकिस्तान सीमक्षेत्रात् शस्त्रास्त्राणाम् अवैधरीत्या प्रवेशप्रकरणे राष्ट्रियान्वेषणाभिकरणेन 4 राज्येषु युगपत् अन्वेषणाभियानं समारब्धम्। अनेकानि आंकिकीयोपकरणानि प्राप्तानि, अग्रिमम् अन्वीक्षणं प्रवर्तमानम्। भगवतः बुद्धस्य प्रमुखशिष्याणां पवित्रावशेषाः मंगोलिया देशस्य राजधानीं उलान बटोर इत्येतां प्रति प्रस्थिताः। बौद्धपरम्परायाः सन्देशेन सह मंगोलिया देशे आयोजिता भवेत् प्रदर्शनी। ईरान देशेन सह संघर्षसन्धेः अवधिवर्धनार्थं संयुक्तराज्यामेरिकादेशस्य अधिकारिणां सिचुएशन रूम इत्येतस्मिन् उपवेशनक्रमः। संयुक्तराज्यामेरिकापक्षतः ईरान देशस्य नौसैन्यव्यूहस्य अपसारणपरः आयातः सङ्केतः। सिंगापुर ओपन इत्याख्यायां बैडमिंटन प्रतियोगितायां भारतस्य द्विगुणितं समाह्वानं। पुरुषयुगलवर्गे सात्विकचिरागौ अथ मिश्रयुगलवर्गे ध्रुवतनीशे अद्य उपान्त्यचक्रे स्पर्धिष्यन्ते। म्यांमार देशस्य राष्ट्रपतिः यू मिन आंग ह्लाइंग इत्यसौ प्रधानमन्त्रिणः नरेन्द्र मोदिनः निमन्त्रणे अद्य प्रभृति भारतस्य आधिकारिकयात्रायां भवेत्। म्यांमार राष्ट्रपतिना साकम् अनेके मन्त्रिणः, वरिष्ठाधिकारिणः अथ व्यापारप्रतिनिधिमण्डलानि अपि आयान्ति। असौ अद्य बोधगयास्थलं प्रति गच्छेत्। तदनु राष्ट्रपतिः यू मिन आंग ह्लाइंग इत्यसौ जून मासस्य प्रथमे दिनाङ्के नवदिल्ल्यां प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिलेत्। अत्रान्तरे उभयोः देशयोः ऐतिहासिक-सांस्कृतिकसम्बन्धेषु विचारविमर्शः अपि भवेत्। तत्रैव असौ अद्य सायं विदेशमन्त्रिणा सह अपि मेलनं कुर्यात्। राष्ट्रियान्वेषणाभिकरणेन भारत-पाकिस्तान सीमक्षेत्रात् शस्त्रास्त्राणाम् अवैधरीत्या प्रवेशप्रकरणे 4 राज्यानां 12 स्थलेषु युगपदेव अन्वेषणाभियानं समारब्धम्। अनेन अभिकरणेन उत्तरप्रदेश, राजस्थान, बिहार, महाराष्ट्र राज्यानाम् आहत्य 12 स्थानेषु गहनान्वेषणं कृतम्। अस्मिन् समन्विताभियानेन अनेकानि आंकिकीयोपकरणानि प्राप्तानि सन्ति। तावत् एतस्मिन्नेव सन्दर्भे अग्रिमम् अन्वीक्षणम् अधुना प्रवर्तमानमस्ति। भगवतः बुद्धस्य प्रमुखशिष्याणां पवित्रावशेषाः मंगोलिया देशस्य राजधानीं उलान बटोर इत्येतां प्रति प्रस्थिताः सन्ति। बौद्धपरम्परायाः सन्देशेन सह मंगोलिया देशे प्रदर्शनी आयोजिता भवेत् इति विशेषः। रिजर्व बैंक ऑफ इंडिया इत्यनेन ह्यः अर्थात् शुक्रवासरे स्वकं वार्षिकं प्रतिवेदनं प्रकाशितम्। प्रतिवेदनस्य अनुसारं विश्वे प्रवर्तमानासु आर्थिकास्थिरतासु अवसादादिषु सत्सु अपि ऐषमः वित्ताब्दे भारतीयार्थव्यवस्थायाः वेगः न बाधितः भवेत्। एतस्मिन् अवधौ देशस्य वास्तविकी सकलगृहोत्पादवृद्धिमितिः प्रतिशतं 9.6 स्यात् इति अनुमितमस्ति। देशे स्थिरनीतीनां कारणेन एव वस्तुतः भारतीयार्थव्यवस्था विपरीतवैश्विकपरिस्थितीनां दृढतया सम्मुखीकरणे सक्षमा अस्ति। अवधातव्यमस्ति यत् IMF, वर्ल्ड बैंक, मूडीज इत्येतैः संस्थानैः अपि भारतीयायाः अर्थव्यवस्थायाः सुदृढता अंगीकृता इति। केन्द्रीय माध्यमिक शिक्षा परिषदा घोषणा कृता अस्ति यत् 12शी कक्ष्यायाः उत्तरपुस्तिकानां सत्यापन पुनर्मूल्यांकनादि प्रक्रिया अधुना जून मासस्य प्रथमदिनाङ्कात् समारप्स्यते। इच्छुकाः छात्राः पटलमाध्यमेन जून मासस्य प्रथमदिनाङ्कतः आवेदनं कर्तुम् अर्हन्ति।
पूर्वम् एषा हि प्रक्रिया मे मासस्य 29 दिनाङ्कात् समुपकल्पिता आसीत्, परं प्रक्रियां स्पष्टां त्रुटिरहितां च विधातुं सः दिनाङ्कः परिवर्तितः। अथ अधुना जून् मासस्य प्रथमः दिनाङ्कः तदर्थं निर्धारितं गतः। छात्राः कीदृशम् अपि प्रश्नं कर्तुं विवरणं वा प्राप्तुं CBSE टेलिकौन्सलिङ्ग् इत्येतदर्थं निर्धारिते सहायतापटले 1-800-11-800-4 इत्यत्र दूरभाषसम्पर्कं कर्तुमर्हन्ति उत रिजल्ट् CBSE 2026 @cbseshiksha.in इत्येतस्मिन् अणुसङ्केते सम्पर्कमपि विधातुं शक्नुवन्ति इति। पश्चिमैशिया सङ्कटमध्ये केन्द्रप्रशासनेन पुनरेकवारं स्पष्टं कृतं यत् देशे पेट्रोल् डीजल् इत्यनयोः शिलातैलयोः कापि अल्पता नास्ति। अन्तःमन्त्रालयीयपत्रकारसम्मेलने प्रशासनेन अभिसूचितं यत् देशे LPG इत्येतस्य वातेन्धनस्य उत्पादनं सर्वदा शीर्षस्तरे अस्ति। अत्रान्तरे प्रशासनं निरूपितवत् यत् असौ ईरान् युद्धस्य स्थित्यां पूर्णतया दृष्टिं सन्धारयति इति। हमारे यहाँ पर पेट्रोल और डीजल और LPG के सफिशिएंट स्टॉक है। LPG प्रोडक्शन ऑल टाइम हाई है, लगभग 92 TMT पर डे। अगर आंकड़ा मैं आपको बताऊं तो लगभग 150 जिले ऐसे हैं जहां पर पेट्रोल में 30% से ज़्यादा की ग्रोथ देखी जा रही है और लगभग 14 ऐसे जिले हैं जहां पर पेट्रोल में 100% से ज़्यादा ग्रोथ है। इसी तरह डीजल के संबंध में 156 जिले ऐसे हैं जहां पर 30% से ज़्यादा ग्रोथ है और 6 जिलों में लगभग 100% से ज़्यादा ग्रोथ है। प्राइवेट ऑयल मार्केटिंग कंपनी की सेल में लगभग 38% की गिरावट है डीजल के संबंध में मैं बता रही हूँ। और इसी तरह ऑयल मार्केटिंग कंपनीज़ के भी बल्क डीजल सेल में लगभग 29% की गिरावट देखी जा रही है। गवर्नमेंट सिचुएशन को रिव्यू कर रही है। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः कर्नाटक गोवा केरलम् इत्येतेषां राज्यानां यात्रायामस्ति। यात्रावधौ उपराष्ट्रपतिः बेङ्गलूरुनगरे आर्ट् आफ् लिविङ्ग् फौण्डेशन् इत्येतस्याः संस्थायाः 45 वर्षसम्पूर्त्यवसरे आयोजिते भव्ये वैश्विकसमारोहे सम्मिलितः अभवत्। एतस्मिन् अवसरे स्वसम्बोधने उपराष्ट्रपतिवर्यः संस्थायाः एतस्याः भूरिशः प्रशंसाम् अकरोत्। असौ कथितवान् यत् अनया संस्थया विविधमहाद्वीपेषु निवसतां जनानां जीवनम् अत्यन्तं प्रभावितं सरलं च कृतमस्ति इति। Today is a celebration of a great vision that has touched the millions of lives across continents. Art of Living centers are there in 181 countries. These millions of lives across continents, cultures, languages, and generations. Old people are here, young people are here, children are here. So many languages we speak. When 181 countries means almost the entire civilization of the mankind is getting linked. केन्द्रीय कृषि मंत्री शिवराज सिंह चौहानः राष्ट्रीय कृषि सम्मेलनस्य अन्तर्वर्तिनि समायोजिते खरीफ अर्थात् वर्षाकालिकशस्याधृते पत्रकारसम्मेलने सम्मिलितः जातः। अस्मिन् सम्मेलने 8 राज्यानां कृषिमन्त्रिणः, राज्यानाम् अधिकारिणः, वैज्ञानिकाश्च सम्मिलिताः समभवन्। एतस्मिन् अवसरे केन्द्रीयमन्त्री अभिव्यक्तवान् यत् देशे 73,100 क्विंटल परिमितानि बीजानि उपलब्धानि सन्ति इति। किसी भी फसल के लिए प्रमुख चीज होती है बीज। मुझे बताते हुए खुशी है कि अपनी खरीफ की फसल 2026 की खरीफ की फसल के लिए 173 लाख क्विंटल की जरूरत है और उपलब्ध है हमारे पास 192 लाख क्विंटल। तो जो जरूरत है उससे 11% ज्यादा बीज की उपलब्धता आज हमारे पास है। 1,74,000 क्विंटल बीज का एक भंडार, राष्ट्रीय बीज भंडार बनाया है। तो बीज की उपलब्धता में कोई दिक्कत नहीं आएगी, इसकी हमने कोशिश की है।
दिल्ल्यां पृथ्वीविज्ञानमन्त्रालयेन उत्थापितस्य नवपदक्षेपस्य स्काईकास्ट इत्याख्यस्य उद्घाटनम् अभवत्। स्काईकास्ट इत्याख्यं प्रणालीं केन्द्रीयपृथ्वीविज्ञानराज्यमन्त्री डॉ जितेन्द्रसिंहः राष्ट्राय समर्पितवान्। अवधातव्यः विषयः अस्ति यत् स्काईकास्ट इत्येषा प्रणाली उन्नता ऋतुनिरीक्षणपरा च प्रणाली अस्ति, या हि वाइफेक्स मिशन इत्येतस्य अभियानस्य अन्तर्गतं विकसिता अस्ति। प्रतिकूलर्तौ विमानस्थानकानां सुरक्षाविषये सूचनां दास्यति एषा हि नवनिर्मिता प्रणाली। प्रधानमन्त्रिणः नरेन्द्रमोदिनः स्वच्छोर्जाश्रितं हरितविकासपरं सङ्कल्पं च संवर्धयितुं तदीये संसदीयक्षेत्रे वाराणसीनगरे वाराणसी विकासप्राधिकरणेन स्टेप टुवर्ड्स ग्रीन एनर्जी इत्येतस्य अभियानस्य समारम्भः सद्यः एव कृतः। वस्तुतः एतस्य अभियानस्य उद्देश्यं वैद्युतवाहनानाम् उपयोगस्य समेधनम् अथ च शिलातैलादेषु निर्भरताम् अल्पां कर्तुं जनजागरणमस्ति। एतस्य कार्यक्रमस्य अन्तर्गतं वाराणसी विकासप्राधिकरणस्य कर्मचारिभ्यः चरणबद्धरीत्या विद्युद्वाहनानि प्रदीयमानानि सन्ति इति। देशस्य राजधान्यां नवदिल्ल्याम् अनुष्ठीयमाने भारत-रशिया शैक्षिकशिखरसम्मेलने भारतस्थः रशियादेशस्य राजदूतः डेनिस अलीपोव इत्यसौ उक्तवान् यत् भारत-रशियादेशयोः मध्ये शिक्षाक्षेत्रे दीर्घकालिकी सहयोगपरम्परा अस्ति। भारतीयनवीनशिक्षानीतेः माध्यमेन वयमपि भारतेन सह शिक्षाक्षेत्रगतान् सम्बन्धान् इतोपि सुदृढीकर्तुं प्रयासं करिष्यामः इति। ईरान देशेन सह शान्तिसहमतेः अवधिवर्धनार्थं संयुक्तराज्यामेरिकादेशस्य अधिकारिणां सिचुएशन रूम इत्येतस्मिन् हि उपवेशनक्रमः जायेत। संयुक्तराज्यामेरिकापक्षतः ईरान देशस्य नौसैन्यव्यूहस्य अपसरणपरः सङ्केतः आप्यमानः अस्ति इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।